राष्ट्रपतिः रामनाथ कोविन्दः अद्यारभ्य त्रिदिवसीयायां जमैकादेशस्य यात्रायां जमैकादेशस्य गवर्नर जनरल सर् पैट्रिक एलन इत्येतेन साकं करिष्यति प्रतिनिधिमण्डलस्तरीया मन्त्रणाम्। मई मासस्य 18तः 21 यावत् सेंट विन्सेंट ग्रेनाडीन्स् इत्यस्य चापि करिष्यति यात्राम्। उपराष्ट्रपतिः एम वेंकैया नायडुः अद्य करिष्यति संयुक्त अरब अमीरात देशस्य यात्रां। भारतस्य पक्षतः शेख खलीफा बिन जायद अल नाहयानस् निधने करिष्यति शोकप्रकटनम्। अपरत्र च विदेशमन्त्री डॉक्टर एस जयशंकरः दिल्ली स्थिते संयुक्त अरब अमीरात देशस्य दूतावासे शोकपुस्तिकायां हस्ताक्षरं विधाय श्रद्धाञ्जलिं समर्पितवान्। निर्वाचनायुक्तः राजीव कुमारः अद्य सम्भालयिष्यति देशस्य प्रमुख निर्वाचनायुक्तस्य पदभारम्। त्रिसदस्यीय निर्वाचनायोगे विंशत्युत्तर-2000 वर्षतः आसीत् आयोगस्य सदस्यः। विश्वस्मिन्नपि विश्वे इन्धनस्य विवर्धमानमूल्यानां मध्ये नेपालदेशेन इन्धनस्य प्रयोगम् अल्पीकर्तुं साप्ताहिक अवकाशस्य संख्या समेधिता। अद्यारभ्य सप्ताहे दिनद्वयस्य सार्वजनिकः अवकाशः भविष्यति। दिल्ली सहितस्य उत्तरभारतस्य भूरिराज्येषु वर्धते भीषणघर्मस्य प्रकोपः। राजधान्यां दिल्ल्यां रविवासरे अपि तापक्रमः 45 डिग्री पर्यन्तं प्राप्स्यति इति अस्ति पूर्वानुमानम्। तत्रैव दक्षिण-पश्चिम-प्रावृट् केरल राज्ये मई 27 आगमिष्यति इति अनुमीयते। अथ च क्रीडायां बैडमिंटन क्रीडायाः थॉमस चषक स्पर्धाया निर्णायके द्वन्द्वे अद्य भारतस्य निर्णायक स्पर्धा इंडोनेशिया देशेन साकं। विजेतृ स्पर्धायाः 73 वर्षाणाम् इतिहासे भारतं प्रथमवारं निर्णायक द्वन्द्वं योत्स्यति। अभिवादये, अहमस्मि सुनीलः जोशी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। राष्ट्रपतिः रामनाथ कोविन्दः अद्यारभ्य त्रिदिवसीय जमैका देशस्य यात्रायां जमैका देशस्य गवर्नर जनरल सर् पैट्रिक एलन इत्येतेन साकं करिष्यति प्रतिनिधिमण्डलस्तरीया मन्त्रणाम्। मई मासस्य 18तः 21 यावत् सेंट विन्सेंट ग्रेनाडीन्स् इत्यस्य चापि करिष्यति यात्राम्। उपराष्ट्रपतिः एम वेंकैया नायडुः अद्य करिष्यति संयुक्त अरब अमीरात देशस्य यात्रां। भारतस्य पक्षतः शेख खलीफा बिन जायद अल नाहयानस्य निधने करिष्यति शोकप्रकटनम्। अपरत्र च विदेशमन्त्री डॉक्टर एस जयशंकरः दिल्ली स्थिते संयुक्त अरब अमीरात देशस्य दूतावासे शोकपुस्तिकायां हस्ताक्षरं विधाय श्रद्धाञ्जलिं समर्पितवान्। ध्येयमस्ति यत् पूर्वराष्ट्रपतेः अल नाहयानस्य मई 13 निधनं जातम् आसीत्। शेख मोहम्मद बिन जायद अल नाहयानः संयुक्त अरब अमीरातस्य नूतन राष्ट्रपतिः प्रचितः अस्ति। शनिवासरे संजाते फेडरल सुप्रीम काउंसिलिंग इति उपवेशने अबुधाब्याः राजकुमारः 61 वर्षीयः शेख मोहम्मदः बिन जायद अल नाहयानः संयुक्त अरब अमीरातस्य तृतीयः राष्ट्रपतिः प्रचितः। संयुक्त अरब अमीरातस्य द्वितीय राष्ट्रपतिः अबुधाब्याः शासकश्च शेख खलीफा बिन जायद अल नाहयानः शुक्रवासरे निधनम् उपगतः आसीत्। एषः 73 वर्षीयः आसीत्। एषः चतुरुत्तर-2000 वर्षस्य नवंबर मासस्य तृतीयातः संयुक्त अरब अमीरातस्य राष्ट्रपतिपदभारं सम्भालयति स्म। प्रधानमंत्री नरेंद्र मोदी संयुक्त अरब अमीरातस्य नूतन राष्ट्रपतित्वेन प्रचिताय शेख मोहम्मद बिन जायद अल नाहयानाय शुभकामनाः प्रदत्तवान्। एकस्मिन् ट्वीट सन्देशे प्रधानमंत्री मोदी विश्वासं व्यक्तवान् यत् शेख मोहम्मद बिन जायद अल नाहयानः गतिशीलः दूरदर्शी च नेता वर्तते। एतस्य नेतृत्वे उभयोः देशयोः मध्ये रणनीतिकं साहमत्यम् इतोपि सुदृढं भविष्यति।
निर्वाचनायुक्तः राजीव कुमारः अद्य सम्भालयिष्यति देशस्य प्रमुख निर्वाचन आयुक्तस्य पदभारं। त्रिसदस्यीया निर्वाचन आयोगे 20-2000 आसीत् आयोगस्य सदस्यः। केन्द्र सर्वकारेण उक्तं यत् गोधूमस्य विवर्धमान मूल्यं वीक्ष्य अस्य निर्यातस्य नियन्त्रणस्य निर्णयः कृतः अस्ति। सर्वकारेण आश्वासितं यत् देशे सार्वजनिक वितरण प्रणाली सुचारुतया कार्यं करिष्यति। एतस्याः अन्तर्गतं प्रायशः 35,81 कोटि जनेभ्यः खाद्यान्नम् उपपाद्यते। अन्ताराष्ट्रीय विपणे गोधूमस्य मूल्यवर्धने सति अपि एषा व्यवस्था सुचारुरूपेण प्रवर्तयिष्यते। अस्मिन् वर्षे भारते गोधूमस्य प्रारम्भिको भण्डारणं 90-100 लक्ष टन भारमितम् आसीत्, यद्धि विगतवर्षस्य प्रारम्भिकभण्डारणस्य अपेक्षया 73-200 लक्ष टन भारमितं न्यूनमस्ति। दिल्ल्याः मुण्डका इत्याख्ये क्षेत्रे एकस्मिन् चतुर्तलीय भवने शुक्रवासरे दुरापन्ने भीषण अग्निकाण्डे 27 जनाः मृत्युम् उपगताः। शवानाम् अभिज्ञानं DNA परीक्षणमाध्यमेन विधीयते। 39 जनाः अधुनापि विलुप्ताः सूच्यते। अग्निकाण्डस्य दुर्घटनायाः कारणानाम् अपि परीक्षणाय फोरेन्सिक् एक्स्पर्ट् इति आपराधिककृत्यपरीक्षणविज्ञानां दलं घटनास्थलस्य परीक्षणनिरीक्षणं च करोति। प्रधानमन्त्रिणा दिल्ली सर्वकारेण च साहाय्यराशेः घोषणा विहितास्ति। वाराणस्याः ज्ञानवापी परिसरस्य सत्यं जनसमक्षम् आनेतुं न्यायालयस्य आदेशे यः सुदृढ सुरक्षाव्यवस्थायाः मध्ये सर्वेक्षणस्य कार्यान्वयनम् आरब्धम् अस्ति। ह्यः ज्ञानवापी परिसरस्य 4 होरापर्यन्तं सर्वेक्षणं दृश्याङ्कनं च जातम्। एतत् सर्वेक्षणं दृश्याङ्कनं च अद्यापि प्रवर्तयिष्यते। सर्वेक्षणस्य अवसरे सर्वे पक्षकाराः उपस्थिताः आसन्। एतत् सर्वेक्षणं शान्तिपूर्णरीत्या सम्पूर्तिं गतम्। न्यायालयस्य आदेशस्य अनुसारेण मई मासस्य 17 दिनाङ्कं यावत् सर्वेक्षणस्य कार्यं पूरणीयमस्ति। माणिक शाह त्रिपुरा राज्यस्य नवीनः मुख्यमन्त्री भविष्यति। भाजपाध्यक्षस्य निर्देशे दलस्य प्रदेशाध्यक्षः राज्यसभा सांसदश्च माणिक शाह प्रदेशस्य नूतनः मुख्यमन्त्री भविष्यति। विधानसभा निर्वाचनात् पूर्वमेव त्रिपुरायाम् एतत् बृहत् परिवर्तनम् आमान्यते। सः बिप्लव कुमार देवस्य स्थाने विराजितः भविष्यति। युव प्रकरण खेल मंत्रालयेन धर्मशाला क्रिकेट स्टेडियम इति क्रिकेट क्रीडाङ्गणे अन्ताराष्ट्रीय योग दिवसस्य सज्जताम् अवलम्ब्य एकः कार्यक्रमः आयोजितः। एतस्मिन् केन्द्रीय खेल युव प्रकरणानां मन्त्री अनुराग सिंह ठाकुरः प्रतिभागिताम् अकरोत्। एतेन युवजनाः समाकारिताः यत् ते योगकार्यक्रमे अधिकाधिकसंख्यायां भागग्रहणं कुर्युः। 21 जून 2022 हर वर्ष की तरह अंतर्राष्ट्रीय योग दिवस है और इसीलिए हर मंत्रालय ने ये प्रयास किया है कि 75 दिन पहले से हमने शुरुआत की कि कोई ना कोई दिन ऐसा चिन्हित किया जाए जब एक मंत्रालय अपने देश भर के अधिकारियों, कर्मचारियों, वहाँ की स्थानीय जनता के साथ जुड़कर जागरूकता के लिए योग करेंगे। कहीं ना कहीं जितनी जागरूकता होगी उतना ही लोगों को इसका लाभ मिलेगा। हम सब ये प्रयास करेंगे कि अगले कुछ दिनों में अपने अपने सोशल मीडिया के हैंडल से और आप मीडिया के मित्रों के माध्यम से योग के प्रति और जागरूकता उत्पन्न करें, ताकि इस बार 21 जून 2022 को जब हम आज़ादी का अमृत महोत्सव मना रहे हैं उस समय अंतर्राष्ट्रीय योग दिवस पर इतने लोग देश भर में योग करें कि अगले पिछले सारे रिकॉर्ड टूट जाएं। तेलंगाना स्थितायाः केन्द्रीय संस्कृत विश्वविद्यालयस्य आदर्श शोध संस्थायाः संस्कृत परिषदा पद्मश्रीः इति पुरस्कृतं संस्कृत महाकविं श्रीभाष्यं विजयसारथिवर्यम् आश्रित्य त्रिदिवसीया राष्ट्रीया संगोष्ठी सद्य एव आयोजिता। सारस्वतोत्सवे अस्मिन् सम्पूर्णदेशात् उपस्थितैः प्रायः 35 संस्कृतविद्वद्भिः श्रीभाष्यं विजयसारथिवर्येण रचितानि काव्यानि अवलम्ब्य स्वकीयशोधपत्राणि प्रस्तुतानि। कार्यक्रमे अस्मिन् आचार्यः वेम्पटिकुटुम्बशास्त्री, आचार्यः पेन्ना मधुसूदनश्च श्रीभाष्यं विजयसारथिवर्यस्य संस्थया संस्कृतसेवायै सम्मानितौ।
श्रीभाष्य विजयसारथि महाकविः प्रायः 16 प्रक्रियासु स्वकाव्यानि अरचयत्। तदनन्तरं केन्द्रीयसर्वकारः एनं महानुभावं पद्मश्री पुरस्कारेण सम्मानितः। तस्मात् कारणात् एतस्य महाकवेः काव्यानि उद्दिश्य 3 दिवसीया संगोष्ठी संस्कृतपरिषद आरचिता अस्ति। अस्यां संगोष्ठ्यां प्रायः भारतदेशस्य विभिन्नेभ्यः विश्वविद्यालयेभ्यः 30 अधिकाः पण्डिताः आहूताः वर्तन्ते। न्याय, वैशेषिक, वेदांत, अद्वैत, द्वैत, व्याकरण, साहित्य इत्यादिषु शास्त्रेषु निष्णाताः कविपण्डिताः अत्र आहूताः। न केवलं साहित्य रचनाम् अपि तु सर्ववैदिक संस्थानमिति काञ्चित् धार्मिक प्रचार संस्थामपि संस्थापितवान्। सर्ववैदिक संस्थानं प्रतिवर्षं श्रीभाष्यं विजयसारथि राष्ट्रीय संस्कृत पुरस्कारेण पण्डितान् सम्मानयति। विगतवर्षस्य पुरस्कारः विश्रुतेभ्यः संस्कृत पंडितेभ्यः कुटुम्बशास्त्रिवर्येभ्यः पुरस्कारः प्रदत्तः। ऐषमः केन्द्रीय साहित्य अकाडेमी पुरस्कारेण सम्मानितेभ्यः पेन्ना मधुसूदन वर्येभ्यः प्रदत्तः इति मोदावहः विषयः। सद्यैव वाराणसी स्थितेन चंद्रमौली इंटरनेशनल ट्रस्ट संस्कृत गुरुकुलेन वाराणस्या संस्कृत शास्त्र संरक्षण परा एका बृहती शास्त्र चर्चा स्वरूपिणी विद्वद्गोष्ठी आयोजिता, यत्र प्रायः 40 मूर्धन्य संस्कृत विद्वद्भिः प्रमाण विमर्शः उत वा आत्मनः स्वरूपं कीदृशं समष्टिः व्यष्टिः वा इति विषये अपूर्वा चर्चा विहिता। अस्याः गोष्ठ्याः आध्यक्षं पद्मभूषणम् इति अलङ्करणालङ्कृतेन न्यायदर्शनमर्मज्ञेन आचार्य वशिष्ठ त्रिपाठीवर्येण कृतम्। कार्यक्रमे अस्मिन् 26 वर्षीयः पद्मश्रिया विभूषितः योगाचार्यः शिवानन्दवर्यः अपि उपस्थितः आसीत्। राजस्थान, पंजाब, हरियाणा, दिल्ली, उत्तर प्रदेश, मध्य प्रदेश सहितेषु उत्तर पश्चिम भारतस्य समतलीय क्षेत्रेषु पश्चिम मध्य भारतस्य विदर्भ क्षेत्रे च आगामी दिनद्वयं यावत् भीषण निदाघलहरी चलिष्यति। ऋतुविज्ञान विभागेन राजस्थान, मध्य प्रदेश, पश्चिम उत्तर प्रदेश, हरियाणा चेति राज्येषु तीव्र भीषण निदाघ घर्मलहरी विषये आगामी दिनद्वयं यावत् नारंग रक्तवर्णीया संचेतना प्रख्यापितास्ति। बैडमिंटन क्रीडायाः थॉमस चषक स्पर्धायाः निर्णायके द्वन्द्वे अद्य भारतस्य निर्णायक स्पर्धा इंडोनेशिया देशेन साकम्। विजेतृ स्पर्धायाः 73 वर्षाणाम् इतिहासे भारतं प्रथमवारं निर्णायक द्वन्द्वं योत्स्यति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।